अहिंसा परमो धर्मस्तथा अहिंसा परं तपः। अहिंसा परमं सत्यं यतो धर्मः प्रवर्तते। अयि धर्मपरायणाः सत्यप्रियाः च सुहृद्दर्शकाः। वार्तावल्याः अभिनवे एतस्मिन् अंके नमनाञ्जलिं प्रदर्श्य भवतां भवतीनां च पौनःपुन्येन स्वागतं करोमि। अहमेषः गवीशद्विवेदी। वार्तावल्याः 24+500तमे अंके अहं लता वशिष्ठः अपि अभिवादये सुहृदः वार्तावली वीक्षकान्। विविध प्रभागैः वयं संस्कृतसम्बद्धाः विशिष्टसामग्रीः प्रदर्शयामः इति तु भवन्तः जानन्ति एव। तत्रैव आदौ केन्द्रज प्रभागे भवति क्रमः सुभाषितप्रदर्शनस्य। सत्यम्, एतदङ्कीयं च सुभाषितमस्ति स्वातन्त्र्यमाहात्म्यख्यापकम्। पारतन्त्र्याभिभूतस्य देशस्याभ्युदयः कुतः अतः स्वातन्त्र्यमाप्तव्यमैक्यं स्वातन्त्र्यसाधनम्। जो देश पराधीन या परतंत्र है उसका विकास संभव नहीं है, अतः स्वतंत्रता और एकता को अपना साधन बनाकर ही राष्ट्र की प्रगति सुनिश्चित की जा सकती है। A nation that is dependent or under subjugation cannot progress. Therefore, only by adopting freedom and unity as our guiding principles can the progress of the nation be ensured. वस्तुतः समग्रमेव जगत् अस्ति परिवर्तमानम्। परिवर्तनकारणभूताः च भवन्ति विविध घटनाक्रमः। तासु एव घटनासु सप्ताहावधौ जाताः काश्चन प्रमुखाः घटनाः यथाक्रमम् अत्र प्रदर्शयामः प्रवाहमयस्वरेण। परीक्षा पे चर्चा इत्याख्यस्य प्रसिद्धस्य प्रकल्पस्य माध्यमेन प्रधानमन्त्री नरेन्द्र मोदी छात्रैः सह कृतवान् संवादम्। परीक्षा सम्बद्धेषु विषयेषु अवसाद विमुक्तेः अवधानयुतस्य अध्ययनस्य च आवश्यकतायां कृतवान् चर्चाम्। आदमपुर विमानपत्तनस्य नूतनं नाम श्री गुरु रविदास जी महाराज जी एयरपोर्ट इत्येतत् कृतवान् प्रधानमन्त्री। पंजाब यात्रावधौ हलवारा लुधियाना सिविल टर्मिनल इत्येतत् अपि उद्घाटितवान् असौ। श्री गुरु रविदास वर्यस्य जन्मजयन्त्यवसरे आयोजिते कार्यक्रमे असौ अवदत्, श्रद्धेयस्य रविदास वर्यस्य आशीर्वादेन वयं विकसित भारतपरं लक्ष्यम् अवश्यम् आप्नुयाम। संसदः उभयोः सदनयोः राष्ट्रपतेः अभिभाषणे धन्यवाद प्रस्तावः पारितं गतः। राज्यसभायां चर्चावधौ कांग्रेस दलं भृशं तर्जितवान् प्रधानमन्त्री। असौ कथितवान्, कस्यापि अपमानने पृष्ठतः न भवति कांग्रेस दलम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ओडिशा प्रवासावधौ महाराजा श्रीरामचन्द्र भंजदेव विश्वविद्यालयस्य सूचना प्रौद्योगिकी परिसरस्य अकरोत् उद्घाटनम्। आयुष चिकित्सालयस्य ओडिशा कृषि प्रौद्योगिकी विश्वविद्यालयस्य च परिसरं समेत्य अनेकासां परियोजनानां स्थापितवती आधारशिलाः। जम्मू कश्मीर यात्राक्रमे केन्द्रीय गृहमन्त्री अमित शाहः भारत पाकिस्तान सीम्नि स्थितस्य गुरनाम बॉर्डर आउटपोस्ट इत्येतस्य स्थलस्य निरीक्षणं कृतवान्। उत्तरप्रदेशे प्रवर्तमानायाः विशेष गहन पुनरीक्षण प्रक्रियायाः अन्तर्गतं मतदातृसूच्यां परिष्करणार्थम् अवधिः वर्धितः। प्रदेशस्य मुख्य निर्वाचनाधिकारी नवदीप रेणवाः संसूचितवान्, अन्तिमा सर्वथा परिष्कृता च मतदातृसूची एप्रिल मासस्य 10 दिनाङ्के भविष्यति प्रकाशिता। भारत संयुक्त राज्य अमेरिका देशयोः मिथः मध्यावधि व्यापार सहमतिः उद्घुष्टा। संयुक्त राज्य अमेरिका देशः भारतीयोत्पादेषु वाणिज्यिककरं प्रतिशतं 18 मितम् अकरोत्। अनेन निर्णयेन भारतीय निर्यातकाः सूक्ष्म लघुमध्यमोद्योगाः च भवेयुः लाभान्विताः। जयपुरस्थस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य 26 स्थापना दिवस समारोहः शुक्रवासरे समाचरितं गतः। कार्यक्रमे जयपुरस्थाः वरिष्ठाः आचार्याः, संस्कृत विद्वांसः, सन्यासिनः, विधायकाः, उत्तराखण्ड संस्कृत विश्वविद्यालयस्य च कुलपतिः उपस्थिताः अभवन्। भारतीय ज्ञान परम्परा सम्पोषणक्रमे एषः विश्वविद्यालयः प्रगतिं कुर्यात् इति सर्वैः एकस्वरेण उद्घुष्टम्। अंडर 19 क्रिकेट वर्ल्ड कप इत्येतस्यां प्रतियोगितायां विजयश्रियं समार्जयत् भारतीयं दलम्। प्रतियोगितायाः अन्त्यचक्रीयस्पर्धायाम् इंग्लैंड दलं 100 धावनाङ्कैः पराजित्य भारतीय दलम् अर्जितवत् 6ठं कीर्तिमानम्।
देश-विदेशगताः प्रमुखघटनाः अभिज्ञाय सम्प्रति क्रमः वृत्तप्रस्तुतेः। तस्मिन्नेव क्रमे नौसैन्यस्य तादृशः नूतनः प्रकल्पः दृष्टिपथम् आगतः, यः पुरातनः सन् अपि अद्यतनः अस्ति। INSV कौण्डिन्य इत्याख्यः नौसेनायाः उडुपः एव अस्ति वार्तावल्याः वृत्तप्रस्तुतिक्रमे विषयभूतः। अपौरुषीयत्वेन कथितेषु वेदेषु सन्दर्भान्विताः सन्ति विभिन्नाः विषयाः। विपुलज्ञानस्य प्रमाणमिदमस्ति यत् विश्वस्मिन् हि विश्वे वेदाश्रितः भारतीया ज्ञानपरम्परा संस्कृतिः च संवर्धिते सञ्जाते। अनुक्रमं तावत् तत्र हि वेदेषु प्राचीनायाः भारतीयार्थव्यवस्थायाः अपि उल्लेखः दृष्टिप्रायः अस्ति। वेदेषु अस्याः अर्थव्यवस्थायाः यथेष्टं प्रमाणं निहितमस्ति यत् वैदिकयुगवासिनः अपेक्षिताम् अर्थव्यवस्थां प्राप्तुं न केवलं भारते प्रत्युत विदेशेषु अपि व्यापारं कृतवन्तः आसन्। एतदर्थं ते जनाः समुद्रगतां यात्रां कृत्वा वाणिज्यपराः क्रियाः साधयन्तः आसन्। प्राचीनैः जनैः तस्मिन् समये व्यापारोपयोगिनः वस्तूनि नौकानां माध्यमेन विविधदेशेभ्यः सम्प्रेषितानि, अथ समस्तविश्वस्य सम्मुखं स्वीयं श्रेष्ठत्वमपि प्रतिपादितम्। तावत् वैदिकसाहित्ये नौकाभिः साधितायाः समुद्रयात्रायाः च वर्णनं मिलति। तत्र हि ऋग्वेदे लिखितमस्ति यत् अरित्रं वां दिवस पृथु तीर्थे सिन्धुना रथः धिया युयुस्त्र इन्दवः इति। व्यापारोद्देशेन निर्मिताः एताः नौकाः पूर्णरूपेण स्वदैशिकरीत्या निर्मिताः आसन्। कालान्तरे एतस्य निर्माणविधिः लुप्तः जातः, परञ्च साम्प्रतं भारतीय नौसेनया स्वीयदले एकः पोतः भारतीय नौसेना नौकायनपोतः कौण्डिन्य इत्यभिनामधेयकः पोतः समाविष्टः कृतः अस्ति। यः हि प्राचीन नौका निर्माणविधेः अन्तर्गतं निर्मितः अस्ति। अयं हि भारतीयः प्रसिद्धः पोतः प्राचीनगतया सीवन निर्माणपद्धत्या सुसज्जितः सः पोतः अस्ति यः जनैः विस्मृतः जातः। सम्पूर्णः पोतः हस्तशिल्पकौशलस्य स्वदैशिकसामग्रीणां च साहाय्येन निर्मितः अभवत्, यो हि प्राचीनव्यापारमार्गाणाम् अन्वेषणं कृत्वा ओमानदेशस्य ऐतिहासिकयात्रार्थं गतः। अजन्ता गुहायाः भित्तिषु चित्रितचित्रेण प्रेरितस्य एतस्य पोतस्य नाम प्रसिद्धस्य भारतीय नाविकस्य कौण्डिन्यस्य नाम्नि स्थापितमस्ति। अस्मिन् जलपोते नैकानि भारतीयानि प्रतीकात्मकरूपाङ्कनानि उद्धृतानि सन्ति। नारिकेलरज्ज्वा आम्रादिकाष्ठैः नैकैः वस्तुभिः निर्मितः एषः पोतः सागरीयजलस्य प्रतिरोधी अस्ति। भारतीय नौसेना संस्कृति मन्त्रालययोः अथ गोवा राज्यस्य समवायस्य सहयोगेन क्रियान्वितः अभवत् अयं पोतः। कौण्डिन्यः भारतस्य समृद्धं प्राचीनं च सागरीयं न्यासं वैश्विकमञ्चे प्रस्तौति। अयं पोतः रेखाङ्कयति यत् भारतं प्राचीनकालादेव सामुद्रिकव्यापारे, सांस्कृतिकसम्पर्के अथ अन्ताराष्ट्रियसम्पर्केषु अग्रणीभूतमासीत्। एतेन साकमेव अयं पोतः आधुनिकसमये सामुद्रिकरणनीतेः माध्यमेन भारतस्य सॉफ्ट पावर अर्थात् आर्थिकीं, सांस्कृतिकीं च शक्तिं शक्तां करोति। निधि तिवारी विहितं वार्तावली वृत्तं डीडी न्यूज़। मसाला ओए, छोलिए दा या लोबिए दा, पंजाबी छोले दा या पिंडी चने दा। अब छोलिया हो या लोबिया, पंजाबी छोले या पिंडी चने, सब कुछ मजेदार बने। विभाग अनेक, कंप्लेंट बॉक्स 1। किसी भी सरकारी दफ्तर, विभाग या बैंक से जुड़ी शिकायत के लिए pgportal.gov.in पर जाएं, रजिस्टर करें, संबंधित विभाग चुनें, शिकायत दर्ज करें और ट्रैकिंग आईडी नोट करें।
SMS या ईमेल पर एक्नॉलेजमेंट पाएं और शिकायत का जवाब सीधे मंत्रालय से प्राप्त करें। अब तक 1,12,00,000 से अधिक भारतीयों ने भरोसा जताया। CP ग्राम्स, आपकी हर शिकायत का हल। अभी शिकायत दर्ज करें pgportal.gov.in। मैसेज डियर इन्वेस्टर, एक एक्सपर्ट स्टॉक टिप खास आपके लिए। ये ऐप डाउनलोड करो और पैसे डबल करो। एक्सपर्ट जी, बदमाश का बाप हूँ मैं। ऐप डाउनलोड करने से पहले मैं आपका पूरा रिपोर्ट कार्ड निकालूंगा। मैं मूर्ख नहीं हूँ। डिस्टेंस UPI कहता है, अगर कोई ऐसी सलाह दे तो पहले एडवाइजर की पूरी जांच कर ले और कहे मैं मूर्ख नहीं। जाइए, आप भी किसी का टेस्ट लीजिए। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। इच्छाओं की कोई उम्र नहीं होती, आज हो या कल आंखों में हरदम चमकती। हाँ, करनी है तैयारी, NPS जरूरी है। हमारा डेजर्ट आ गया पर हमारी चैंपियन नहीं आई अब तक। बिल भरने के पहले तो आएगी ना। So girls, क्या हो रहा है? बिल हो रहा है। चल अपना कार्ड दे। पिन दे। RBI कहता है अपना पिन, OTP, CVV या इंटरनेट बैंकिंग पासवर्ड किसी को ना दे। ऑनलाइन बैंकिंग सिर्फ अपने ही कंप्यूटर, मोबाइल और सिक्योर नेटवर्क से करें। हाँ, ये खाने की चैंपियनशिप थी क्या? RBI कहता है जानकार बनिए, सतर्क रहिए। गोल्डी छोले मसाले, जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। भारतीय ज्ञान परंपरा प्राचीनाः च प्रविधयः सततं प्रकाशमागच्छेयुः इति कामयामहे वयम्। प्राचीन प्रविधि परम वृत्तम अभिज्ञाय संप्रति क्रमः त्रिज्या प्रभागांतरवर्तिनः संवाद प्रदर्शनस्य। प्रियदर्शकाः, भवद्भ्यः सर्वेभ्यः अपि मम नमस्कारः। वार्तावल्याः साक्षात्कारक्रमे अद्य विशिष्टः कश्चन अतिथिः अस्मत्समक्षम् उपस्थितः अस्ति। यदीयं नाम डॉक्टर हर्षित मिश्रः इति। एष महोदयः वस्तुतः संयुक्तराज्यामेरिकादेशे अभियान्त्रिकी विषयेण सह सम्बद्धः। तत्र शोधकार्यादिकं नाम अध्यापनादिकमपि सहैव तत्र सम्पादयन् अस्ति। अतः विशेषतः संस्कृतविज्ञत्वमपि भजते। डॉक्टर हर्षितवर्य, भवतः स्वागतं वार्तावल्यां। नमस्ते। अत्र मम प्रथमः प्रश्नः यत् कथमिव संस्कृतं प्रति भवदीया रुचिः नाम जागरिता? सर्वप्रथमस्तु भवतां च दूरदर्शनपरिषदः अहम् अतीव आभारः व्याहरामि। मुख्यतः मम मातापक्षतः तु संस्कृतविद्वांसाः सन्ति एव, तस्मात् तु बीजरूपेण संस्कृतम् आसीदेव। यदा मम अभ्यन्तरणकाले एव मम मित्रेण सह परिचयः जातः, तत् एवं कथ्यते खलु, यदा ईश्वरस्य कृपा वर्तते एवं च सत्सङ्गः जायते, तस्मादेव संस्कृतस्य बोधनं च ज्ञानं प्रवर्धते खलु। तर्हि एकेन मित्रेण सह वार्तां कृत्वा तद् बीजं प्रस्फुटितम्। तदनन्तरम् एव यत्नेन च वैदुष्यां संगेन एवं सर्वं कृत्वा मम संस्कृते गतिरपि उद्भूता। एवं यथा अहं ज्ञातवान्, भवान् तत्र काव्यमपि पठितवान्, औपचारिकं तत्र उपाधिमपि गृहीतवान्, ज्योतिषशास्त्रमपि भवान् अधीतवान् केन्द्रीयसंस्कृतविश्वविद्यालयतः। अहं ज्ञातुकामः यत् भारतीयज्ञानपरम्परायां नाम भवदृशा के नाम आधुनिकाः विषयाः, अद्वितीयविषयाः सन्ति, नाम यान् पठित्वा आधुनिकः समाजः अपि अधिकप्रेरणां लब्धुं शक्नुयात्। अस्मिन् काले विचारद्वयं वर्तते। प्रथमस्तु पाश्चात्यविचारः, द्वितीयस्तु अस्माकं भारतीयविचारः। तत्र पाश्चात्यविचारे किं भवति,
पंचभूतानां प्रयोगः कथं करणीयः, प्रायः संसाधनानां प्रयोगः कथं करणीयः एवमेव विचार्यते। तस्य कापि परिधिः न निर्धारिता। सत्यं। पश्यतु, यथा अस्मदीयशास्त्रेषु यादृशी व्यवस्था निर्दिष्टा, तस्मिन् किं भवति, यदि अस्माभिः गृहनिर्माणं क्रियते, गृहस्य निर्माणं क्रियते, तर्हि गृहनिर्माणम् अनन्तरम् अस्माभिः वास्तुपूजनं करणीयं भवति। तस्मिन् वास्तुपूजने येषां जन्तूनां गृहस्य उन्मूलं जातं, गृहात् उन्मूलनं इतस्ततः तेषामपि यत् किमपि तत्र तस्य प्रायश्चित्तार्थं यज्ञं वा पूजनं वा अन्नदानम् इत्यादिकं करणीयं भवति। प्रायस्तु तस्य अभिप्रायः कः, अन्येषां जन्तूनां हानि न्यूना भवेत् इति विचारः। पर्यावरणपरं चिन्तनं। एवं अस्मदीयशास्त्रेषु प्रायः मुहूर्त आदि इत्यस्य चिन्तनं विद्यते। तस्मिन् मुहूर्तशास्त्रे किं निगदितं, तत्र आकाशादि पञ्चतत्त्वानां साम्यं, ऋतूनां साम्यं, ग्रहाणां साम्यं, एतेषाम् अनुकूल्यं अनुकूल्यं किं भवति, ये के अपि कर्ता सन्ति कार्यस्य, तस्य कर्तॄणाम् आनुकूल्यं कथं भवेत्, एवमपि चिन्तनम् अस्मदीयशास्त्रेषु दृश्यते। एवम् उच्यते यत् अस्माभिः तु ग्रहः तु साध्यते, किन्तु ग्रहः न बाध्यते। तर्हि ग्रहगणना तु सम्यक् रूपेण क्रियते, अस्माकम् आचार्यैः सम्यक् रूपेण कृता विद्यते, परन्तु तैः कदापि ग्रहाणां गतिः न बाधिता। एवमपि ज्ञेयं विद्यते। सहैव मम प्रश्नः, यत् इदानीं तत्र दृश्यमानमस्ति अस्माभिः, यत् शोधकर्मणि एवं तत्र यद् एवं जातं तस्य एव पिष्टपेषणं प्रायशः जायमानमस्ति, तर्हि ततः नाम तद् अतिरिच्य अपि नाम शोधप्रविधेः प्रयोगः पाश्चात्यानुकूलः शोधप्रविधिः वा स्यात् वा प्राच्यप्रविध्यनुकूलः वा शोधः स्यात्, तर्हि कथम् एतयोः समन्वयनं स्यात्? आधुनिकसूचनासमृद्धकाले प्रायः शोधकर्तॄणां मनसि एकः विचारः उत्पद्यते यत् मम शोधः तु यशस्करः भवेत्। सर्वे अपि सर्वेषु स्थलेषु मम शोधकार्यस्य चर्चा परिचर्चा भवेत्। एवं तु प्रायः न करणीयः भवति, यतोहि अस्मिन्नेव काले वैयाकरणशास्त्रस्य एकेन छात्रेण पाणिनेः एकस्य सूत्रस्य तस्य तर्हि भवान् जानाति एव, तर्हि तस्य उद्बोधनं कृतं यत् पाणिनि अनन्तरं केनापि तस्य सूत्रस्य मूल अभिप्रायः मूलभावः न गदितः। तर्हि हठात् किमपि शोधकार्यं न करणीयं। शोधकार्यं तु भवति या ग्रन्थकर्तुः मूल भावना विद्यते। प्रायः अस्माकं भारतीयपरम्परायां कूटरूपेण ग्रन्थादिकं रचितं विद्यते खलु। तस्य कूटस्य क्रमेण कीदृशं उद्घाटनं भवेत् एवमेव करणीयम्। अहम् उदाहरणं प्रदास्यामि अधुना। प्रथमस्तु अस्माभिः बृहत्संहितायां तस्य उदाहरणं पश्यतु। तदा वृष्टिकाले वृष्टिसम्बद्धि, यतोहि मम शोधकार्यमपि वर्षा एवं च जलक्षेत्रस्य सम्बद्धः विद्यते, तर्हि तत्र किं भवति, प्रायः सूर्यस्य भङ्गिमा कीदृशी भवति, लालिमायुक्तो भवेत् वा पीतवर्णो युक्तो भवेत् वा पिङ्गलवर्णीय भवेत्, तस्य अनुसारम् अस्मदीयशास्त्रेषु
वर्षाफलानि उच्यते खलु। परन्तु आधुनिक दृष्ट्या वयं सूर्यं न द्रष्टुं पारयामः खलु। तर्हि अधुना कैमरा आदिकं विद्यते तर्हि तस्य चित्रं नीत्वा किं करणीयं भवति, कंप्यूटर विजन आदि टेक्नोलॉजी द्वारा तस्य एकं किमपि एल्गोरिदम करणीयम्। एवं एकवारं तस्य तुलना अस्मदीय शास्त्रे लिखितं यत्किमपि फलं विद्यते तेन करणीयं भवति। तर्हि अस्माभिः ज्ञायते यत् तादृशं फलं कथं वयं प्राप्नुमः, यतोहि सूर्यस्य आभा तु तस्य तापमानस्य अपि परिचयं ददाति। तर्हि तस्य अनुसारं किमपि पर्यावरणे किमपि परिवर्तनं भवितुम् अर्हति, किमपि ऋतुचर्या तस्मिन् परिवर्तनं भवितुम् अर्हति, एवं सर्वं सम्भवति। तस्मादेव अस्माकं शास्त्रीय परंपरा रक्षिता भवेत् इति मम विचारः। एवं नाम तदानीं नाम शोधादीनामपि वैशिष्ट्यम् अधिकं भवेत्। सत्यम्। अस्तु, अहं तावत् अन्तिमं प्रश्नं प्रष्टुकामः। तत्र भवान् आधुनिकी प्रविधिविज्ञः, संस्कृतविज्ञः अपि। तर्हि ये छात्राः विज्ञानक्षेत्रेण सम्बद्धाः सन्ति अथवा नाम संस्कृतक्षेत्रेण सम्बद्धाः आधुनिकाः पारम्परिकाः वा ये सन्ति छात्राः, नाम तान् सर्वान् संयोज्य भवान् किं नूतनतया सन्देष्टुम् अर्हति? तर्हि शोधप्रवृत्तिः तु सर्वेषां छात्राणां तु एका एव भवेत्। तर्हि यथा मया पूर्वम् उक्तं यत् जनाः मुग्धा भवेयुः सा विचारः न स्यात्। परन्तु शोधकार्ये तु श्रमेण कार्यं कर्तव्यमेव। पुनश्च राष्ट्रस्य चिन्तनम् अपि भवेत्, यथा कथम् एवं लोक उपकारकं भवेत्, राष्ट्रस्य परिवर्धनं भवेत्। अस्मिन् विषये मया एकं पद्यम् अपि विरचितं विद्यते भुजङ्गप्रयाते। भवान् पद्यमपि रचयति? आम्। तर्हि सर्वेभ्यः छात्रेभ्यः मम सन्देशः विद्यते, सशोधो भवेत् कामनायाः विहीनः, भवेत् रोचकस्तत् शिशुभ्यो गुरुभ्यः। एवं रहस्यं प्रयच्छेन् नवीनां च दृष्टिं, एवं प्रवर्धेत राष्ट्रं सुखं च स्वकीयम्। एवं तर्हि राष्ट्रस्य अपि वृद्धिः स्यात्, स्वस्य अपि वृद्धिः स्यात्, स्वस्य सुखस्य अपि वृद्धिः स्यात्। एवम् उद्भावना कृता भवता। बहु सम्यक्। मन्ये अस्मदीयाः येपि दर्शकाः सन्ति, नाम अभियान्त्रिकी क्षेत्रप्रीताः ये सन्ति, नाम अभियान्त्रिकी क्षेत्रप्रियाः वा ये सन्ति, ते सर्वेपि नाम मुग्धमुग्धाः भवेयुः। ये संस्कृतप्रियाः, ये साक्षात् संस्कृतक्षेत्रेण सम्बद्धाः सन्ति, ते विशेषतः नाम प्रेरिताः भवेयुः इति उद्भाव्य अहम् अत्र भवते पुनरपि वार्तावलिकार्यक्रमे तत्र शुभकामनाः व्याहरामि। नमो नमः। नमो नमः, अतीव धन्यवादः। वार्तावल्यां त्रिज्या प्रभागगतः एषः संवादः नूनं सर्वेभ्यः अपि रोचेत। अवश्यमेव। इतः परम् इतोपि रुचिकरं चित्ताकर्षकं संगीतसंवलितं वन्दनापरं च प्रभागं प्रस्तोतुं यथा प्रतीक्षारताः स्मः वयं, तथैव स्युः दर्शकाः अपि। अविलम्बं तर्हि प्रस्तूयते संस्कृतसङ्गीतनिर्झरीक्रमः। त्वं हि दुर्गा दश प्रहरणधारिणी, कमला कमलदलविहारिणी, वाणी विद्यादायिनी, नमामि त्वां, नमामि कमलां अमलामतुलां, सुजलां सुफलां मातरं वन्दे मातरं। शुभ्रज्योत्स्ना पुलकितयामिनी, पुल्लकुसुमित द्रुमदलशोभिनी, सुहासिनी सुमधुरभाषिणी,
सुखदां वरदां मातरं वन्दे मातरं वन्दे मातरं वन्दे संस्कृत संगीत निर्झरी क्रमे विशिष्टां प्रस्तुतिम् आकर्ण्य संस्कृत गीत संगीतादि संबद्धैः मनोभावैः अवश्यं पूर्णाः स्युः तत्र भवन्तः सर्वे अपि। वार्तावली कार्यक्रमः एषः भवतां संस्कृत दर्शकानां शुभकामनाभिः सहयोगेन एव स्वकं सपादपञ्चशततमम् अङ्कम् आगामिनि सप्ताहे प्रस्तोष्यति। तदर्थमपि भवन्तः परामृशन्तु अथ अस्मान् वार्तावलीगणीयान् आज्ञापयन्तु पुनरागमनाय। स्वस्ति स्यात् नः वश्च। नमो नमः। सब तो आ गए।